अथ श्री अथ श्रीमन्नारायणीयं चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनम्। हिरण्याक्षे पौत्रीप्रवरवपुषा देव भवता हते शोकक्रोधग्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भः कशिपुरमराराति सदसि प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो विधातारं स खलु तपसि त्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनम् वरल्लब्ध्वा दृप्तो जगदिह भवन्नायकमिदम् परिक्षुन्दन्निन्द्रादहरतदिवं त्वामगणयन् निहन्तुं त्वां भूयस्तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा न दन्नुच्चैस्तत्राप्य किल भवनान्ते च मृगयन् भियायातं मत्वा स खलु जितकाशी ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणा पाणिरधिगतं भवद्भक्तिमहिमा स वै जात्या दैत्यशिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणताम् सुरारीणां हास्यं तव चरणदास्यं निजसुते सदृष्ट्वा दुष्टात्मा गुरुभिरसि शिक्षच्चिरममुम् गुरुप्रोक्तं चासाविदमिदमभद्राय दृढमित्यपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्टेऽर्थतनये भवद्भक्तिवर्यामभिगदति पर्याकुलधृतिः गुरु भ्योरोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनशनगराहारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरोक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान्दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं तुषान्धः प्राहैनं कुलहतकस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलम् स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् हरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भं चलितकरवालोदिति सुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् इति श्रीमन्नारायणीये प्रह्लादचरितवर्णनं नाम चतुर्विंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चविंशतितमं दशकं नरसिंहावतारवर्णनम् स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतम् कम्पः कश्चन सम्पपात चलितोऽप्यम्भोजभूर्विष्टरात्
दैत्ये दिक्षु विसृष्टचक्षुषि महासम्रम्भिनिस्तम्भतः सम्भूतन्न मृगात्मकन्न मनुजाकारौ वपुस्ते विभो किं किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फुज्जद्धवलोग्ररोमविकसद्वर्ष्मा समाजम्भताः तप्तस्वर्णसवर्णघूर्णदतिरोक्षाक्षं सटाकेसरप्रोत्कम्पप्रणिकुम्भिताम्बरमहो जिह्यातवेदौ वपुः व्याप्तमहादरीसकमुखं खड्गोग्रवल्गन्महाजिह्वा निर्गमदृश्यमान सुमहादंष्ट्रायुगोडामरम् उत्सर्पद्वलिभङ्गभीषणहनु रस्वस्थवीयस्तरग्रीवं पीवरदोषतोद्गतनखक्रूरांशुदूरोल्बणम् व्योमोऽलङ्घिगनाघनोपमघनप्रध्वाननिर्धावितस्पर्धालुप्रकरन् तन्नारसिंहं वपुः नूनौ विष्णुरयन्निहम्यमुमिति भ्राम्यद्गदाभीषणम् दैत्येन्द्रं समुपाद्रवन्तमधृता दोभ्यां पृथुभ्याममुम् वीरो निर्गलितोऽथ खड्गफलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोऽद्यतन्त्वामहो भ्राम्यन्तन्दितिजाधमं पुनरपि प्रोद्गृह्य दोभ्याञ्जवात् द्वारेऽर्थोरुयुगे निपात्य नखरान् व्युत्थाय वक्षो भुवि निर्भिन्दन्नधिगर्भनिर्भलगलद्रक्ताम्बुबद्धोत्सवम् पायं पायमुदैरयो बहुजगत्संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तो न मद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं चाखाद्यमाने त्वयि भ्राम्यद्भूमिविकम्पिताम्बुधिकुलौ व्यालोलशैलोत्करम् प्रोत्सर्पत्खचरं चराचरमहो दुःस्थामवस्थां दधौ तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरम् त्वामध्ये सभमिद्धकोपमुषितं दुर्वारगुर्वारवम् अभ्येतुं न शशाक कोऽपि भुवने दूरे स्थिताभीरवः सर्वे शर्वविरिञ्च वासवमुखा प्रत्येकमस्तोषत भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः शान्तस्त्वङ्करमस्य मूर्ध्नि समधा स्तोत्रैरथोद्गायतः तस्या कामधियोऽपि ते निथवरल्लोकाय चानुग्रहम् एवन्नाटितरौद्रचेष्टितविभो श्रीतापनीयाभिदश्रुत्यन्तस्फुटगीत सर्व महिमन्नत्यन्तशुद्धाकृते तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परोऽलङ्घयेत् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् इति श्रीमन्नारायणीये नरसिंहावतारवर्णनं नाम पञ्चविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।